इन्तुनिबवेदगर वह्निनयनं स्यात् पङ्कजवराभय करोत्पलचतुष्कम् अङ्गहिमभूषण विचित्रनयनं स्यात् तुङ्कमकुटोज्ज्वल मनोन्मणिस्वरूपम् तुङ्कमकुटोज्ज्वल मनोन्मणिस्वरूपम् नमो केसरीरूपाय गलतवर्णस्वरूपिणे उग्रदन्धाय सिंहाय धर्मध्यानपादरूपिणे ऊर्ध्वरोमजडाभूष देव्याभिमुखसंस्थिता गजमस्तकमारुह्य मांसभक्षणयेत्सुका गजानां वैरिणं भीमं मृगेन्द्रचण्डिकावः संसेव्योऽत्र उमाध्वरं प्रतिमहान् पूर्णं समागच्छताम् गिरिजोत्सवसन्दुष्टां मृगेन्द्रचण्डिकासनां गौर्योत्सवसेवार्थं शीघ्रं समागच्छताम् गौर्योत्सवसेवार्थं शीघ्रं समागच्छताम् ऋषभं ऋषभं जदुगिरिसदृशं देवी वाहनकेतुकदं धवलं धवलं गगनश्रुतचित्तं गहनसुदृढचित्तम् प्रियतालपुरस्थितमत्प्रियमत्क्रमणं भवतु मत्क्रमणं भवतु मत्क्रमणं भवतु मत्क्रमणं भवतु मत्तमदङ्गजमस्तकपक्ष्णपराक्रमवीरधनुं मधुकरचुम्बितशम्पकपरिवृतमाल्यसुघण्टधरम् नननन मृणनं नननन मृणनं नननन किङ्गिनीधरधरनं जगुकगु जगुकगु तगतिमि तगजनु वेगनडनपदं तत्तत् वेगनडनपदं तत्तत् वेगनडनपदम् तत्तित्तगदिन दीं दीं कुदित्तगदिन दीं दीं कुतगतिन दीं दीं कुतदिगिरतुं तदिगिरतुं तदिगिरतुं तत्तित्तगदिन दीं दीं कुदित्तगदिन दीं दीं कुतगतिन दीं कुतदिगिनतुं तदिगिनतुं तदिगिनतुं तत्तित्तगतिन तीं तित्तगतिन तीं तगतिन तीं तत्तित्तदिगिनतुं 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 तां